श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री रंगनाथ पादुका सहस्रे निर्वेद पद्धतिः एकत्रिंशि। प्रपद्ये पादुकां देवीं परविद्यामिव स्वयं याम् अर्पयति दीनानां दयमानो जगद्गुरुः। प्रपद्ये पादुकां देवीं परविद्यामिव स्वयं याम् अर्पयति दीनानां दयमानो जगद्गुरुः। अपि जन्मनि पादुके परस्मिन् अनगै कर्मभिरीदृशो भवेयम् य इमे विनयेन रङ्गभर्तुः समये त्वां पदयोः समर्पयन्ति परिवर्तयिता पितामहादीन् त्वमिवानन्तमसौ वहत्य नेहा अनुधापि न शौरिपादुके त्वाम् अनगालम्बनमभ्युपैति चित्तम् कमलाद्युषिते निदौ निरीहे सुलभे तिष्ठति रङ्गकोशमध्ये त्वयि तत्प्रतिलम्बने स्थितायां परमन्विच्छति पादुके मनो मे यद्यप्यहं तरलधीस्तव न स्मरेयम् न स्मर्तुमर्हति कथं भवति स्वयं मे वत्से विहारकुतुकं कलयत्यवत्सा का नाम केशव पदावनि वत्सलायाः मातर्मुकुन्द करुणामपि निह्नुवानात् किं वा परं किमपि किल्बिषतो मदीयात् गाढं गृहीत चरणा गमनापदेशात् तत्प्रेरण प्रणयिनी तव चेन्न लीला श्रीभासि काञ्चन पदावनिकैटभारेः पादारविन्द मकरन्द निषेवणेन देवी त्वदन्तिकजुष कथमन्यता मे दीनाक्षराणि न शृणोषि दयाधिका त्वम् मातस्त्वदर्पितभरस्य मुकुन्द पादे भद्रेतराणि यदि नाम भवन्ति भूयः कीर्तिः प्रपन्न परिरक्षण दीक्षितायाः किं न त्रपेत तव काञ्चन पादरक्षे धौवारिकत् विरसन प्रबलान्तरायैर्दूये पदावनि दुराड्य बिलप्रवेशैः तद्रङ्गधाम निरपाय धनोत्तरायां त्वय्येव विश्रमय मंक्षु मनोरथं मे व्यामुह्यतां त्रिविधतापमये निधागे माया विशेष जनितासु मरीचिकासु संस्पृष्ट शौरि चरणावनित्वं स्तेया स्वयं भवसि नश्चर मे पुमर्ते अच्छेद्यया विषयवागुरया निबद्धान् दीनान् जनार्दन पदावनि सत्पथस्था प्रायः क्रमेण भवति परिगृह्य मौलौ कालेन मोचयति नः कृपया सनाता संवाहिका चरणयोर्मणिपादरक्षे देवस्य रङ्गवसतेर् दयिता ननु त्वम् कस्त्वां निवारयितुमर्हति योजयन्ती मातः स्वयं गुणगणेषु ममापराधान् किं वा भविष्यति परं कलुषैकवृत्ते एतावतापि अनुपजातम् अनेहसा मे एकं तदस्ति यदि पश्यसि पादुके ते पद्मा सहाय पद पंकज भोग साम्यम विविध विषय चिंता
सन्तताभिश्चिरं मां जनितकलुषमित्तं देवि दुर्वासनाभिः पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः परिमलपरिवाहै पावनैर्वासयेताः शरणमधिगतस्त्वां शार्ङ्गिणः पादरक्षे सकृदपि विनियुक्तं त्वत् सपर्याधिकारे पुनरपि कथमेनं हस्तमुत्थानयेयम् धनमदम् उदितानां मानवानां समाजे यदि किमपि समीहे कर्म कर्तुं यतावत् परिपदम् उपजातैः प्रत्यवेयां निमित्तैः अवधिरसि यदि त्वं तत्र नैमित्तिकानां शरणमिह न किं मे शौरिपादावनिस्याः अन्तर्लीनैर् अगपरिकरैर् आविलाचित्तवृत्तिः शब्दादीनां परवशतया दुर्जयानीन्द्रियाणि विष्णो पादप्रणयिनि चिरादस्य मे दुःखसिन्धोः पारं प्राप्य भवति परया विद्यया वा त्वया वा गोमायूणां मलयपवने तस्कराणां हिमांशौ दुर्वृत्तानां सुचरितमये सत्पथे त्वत्सनाते तत्त्वज्ञाने तरलमनसां शार्ङ्गिणः पादरक्षे नित्योद्वेगो भवति नियते ईदृशी दुर्विनीतिः काले जन्तून् कलुषकरणे क्षिप्रमाकारयन्त्याः घोरं नाहं यमपरिषदो घोषमाकर्णयेयम् श्रीमद्रङ्गेश्वर चरणयोः अन्तरङ्गैः प्रयुक्तम् सेवाह्वानं सपति शृणुयां पादुका सेवकेति पाषाणकल्पमन्ते परिचित गौतम परिग्रहण्यायात् पतिपद परिचरणार्हं परिणमय मुकुन्द पादरक्षिणी मां पाषाणकल्पमन्ते परिचित गौतम परिगृहण्यायात् पतिपद परिचरणार्हं परिणमय मुकुन्द पादरक्षिणी माम् इति श्री रंगनाथ पादुका सहस्रे निर्वेद पत्तदिः एकत्रिंशी